नमस्ते। काव्यप्रपञ्चे कालिदासः सम्राट्। कालिदासजयन्त्यां तस्मिन् विषये किञ्चित् वक्तुम् अवसरः प्राप्तः इति मम सौभाग्यम्। काव्यस्य प्रयोजनं किम्? काव्यं यशसे, अर्थकृते, व्यवहारविदे, शिवेतरक्षतये, सद्यपरनिर्वृतये, कान्तासंमिततयोपदेशयुजे इति काव्यप्रकाशे उक्तमस्ति। अत्र व्यवहारविदे इति एकं प्रयोजनं। व्यवहारविदः इत्युक्ते दैनन्दिकजीवने कथम् आचरणीयम् इति ज्ञानम्। तत्रापि मित्रत्वविषये कालिदासस्य विचारान् पश्यामः। मालविकाग्निमित्रे राजाविदूषकयोः बकुलावलिकामालविकयोः सख्यं च सम्यक् वर्णितम्। मालविकायाम् अनुरक्तः राजा तया सह मेलितुम् इच्छति। अतः विदूषकं किमपि उपायं कृतवान् वा इति एवं पृच्छति। वयस्य कच्चित् उपेयोपायदर्शने व्यापृतं ते प्राज्ञचक्षुः। विदूषकः तु राज्ञां मनसि किम् अस्ति इति सम्यक् जानाति। अतः मालविकाग्निमित्रमेलनार्थम् उभयोः नृत्यगुरोः मध्ये कलहं जनयित्वा इरावती मालविकयोः नृत्यस्पर्धायाः आयोजनं सः पूर्वमेव कृतवान्। अतः सः प्रयोगसिद्धिं पृच्छ। इत्युक्ते किं किं साधितवान् इति पृच्छतु इति उत्तरं ददाति। मित्रस्य मनोभावानुगुणं स्वयमेव यः उचितं कार्यं करोति सः एव सुहृत्। मित्रयोः देहद्वयम् अस्ति चेदपि हृदयम् एकमेव इति बकुलावलिकामालविकयोः सख्यं निरूपयति। अत्र एकम् उदाहरणम्। देव्याः आज्ञया मालविकायाः पादालङ्करणं करणीयं बकुलावलिकया। यदा मालविका पादप्रसरणं करोति तदा सा सङ्कोचेन सखी मर्शय तावदेनम् इति वदति। बकुलावलिकायाः उत्तरम् एवमस्ति, अयि शरीरमसि मे। अग्रे मेघदूते कालिदासः यक्षमुखात् मित्रलक्षणं बोधयति। यक्षः अलकापुरीं प्रति गच्छन्तं मेघं कुत्र गन्तव्यं, कुत्र रात्रिं यापनीयम् इत्यादीन् विषयान् उक्त्वा प्रातःकाले शीघ्रमेव यात्राम् अनुवर्तय इति प्रार्थयति। यतोहि मित्रकार्ये विलम्बः मास्तु इति एतं श्लोकं वदति। तां कस्याञ्चित् भवनवलभौ सुप्तपारावतायां नीत्वा रात्रिं चिरविलसनात् खिन्नविद्युत्कलत्रः दृष्टे सूर्ये पुनरपि भवान् वाहयेदद्वशेषं मन्दायन्ते न खलु सुहृदाम् अभ्युपेतार्थकृत्याः। अग्रे अभिज्ञानशाकुन्तलात् कानिचन उदाहरणानि। शकुन्तलायाः सख्यौ अनसूया प्रियंवदा च। ते तस्याः सुखाय दुष्यन्तम् एवं प्रार्थयतः। सखी स्नेहः पुनर्मां पुनरुक्तवादिनीं करोति। यथा नौ
प्रियसखी बन्धुजनशोचनीया न भवति तथा निर्वाहय इति। चतुर्थाङ्के विरहवेदनायां निमग्ना अस्ति शकुन्तला। दुर्वासशापविषये उक्त्वा तस्याः शोकस्य वर्धनं मा करोतु इति अनसूया प्रियंवदां वदति। तदा प्रियंवदा एवं पृच्छति, को नाम उष्णोदकेन नवमालिकां सिञ्चयति? सखी कदापि दुःखं न प्रापयति इति अत्र प्रमाणम्। तथापि यदा शकुन्तला दुष्यन्तस्य गृहं प्रति गच्छति तदा शापविमोचनाय किं करणीयम् इति अनसूया एवं वदति। इदम् आत्मनामधेयाङ्कितम् अङ्गुलीयकं दर्शय। किमर्थम् एषा एवं वदति इति शकुन्तला चकिता अस्ति। तदा अनसूया अतिस्नेहः पापशङ्की इति आश्वासयति। सखी सर्वदा हितमेव चिन्तयति। रघुवंशे कुम्भोदरः नाम सिंहः नन्दिनीं खादितुम् उद्युक्तः अस्ति। तां मोचयित्वा आत्मानं खादितुं प्रेरयन् दिलीपः एवं वदति, सम्बन्धमाभाषणपूर्वमाहुवृत्तः सनौ सङ्गतयोर्वनान्ते तद्भूतनाथानुगनार्हसि त्वं सम्बन्धिनो मे प्रणयं विहन्तुम्। सम्भाषणेन मित्रत्वं वर्धते। मित्रस्य प्रार्थनां तिरस्कर्तुं न अर्हति इति अत्र बोधितम्। अन्तिमम् उदाहरणं कुमारसम्भवस्य तृतीयसर्गात्। हरस्य चित्तं वसन्तसाहाय्येन आकर्षय इति इन्द्रः मन्मथम् एवं वदति। मधुश्च ते मन्मथसहाचर्यातसावणुक्तोऽपि सहाय एव समीरणो नोदयिता भवेति व्यादिश्यते केन हुताशनस्य। यथा स्वाभाविकतया वायुः अग्नेः साहाय्यं करोति तथा एव मित्राचरणं भवति इति कालिदासः निरूपयति। कालिदासेन उक्तानि मित्रलक्षणानि अस्मिन् सुभाषिते संग्रहेण पश्यामः। शोकारातिभयत्राणं प्रीतिविश्रम्भभाजनं केन रत्नमिदं सृष्टं मित्रमित्यक्षरद्वयम्। धन्यवादाः।